సాయిరామండి. గరుడ పురాణము 19వ రోజు పారాయణము. శంకరచ్చైవ సర్వచ్చాకా క్షాంతిదః క్షాంతిర్కృన్నరః భక్తప్రియస్తథా భర్తా భక్తిమాన్ భక్తివర్ధనః భక్తస్తుతో భక్తపరః కీర్తిదః కీర్తివర్ధనः కీర్తిర్దీప్తిः క్షమా కాంతిర్భక్తచ్చైవ దయాపరాం दानन्दातारकर्ता च देवदेवप्रिया शुचिः शुचिमान् शुकदो मोक्षः कामच्चाद्धसहस्रपातं सहस्रशीर्षा वैद्यच्च मोक्षद्वारन्तदैव चां प्रजाद्वारं सहस्राक्षः सहस्रकर एव च शुक्रच्च सुकिरीटी च सुग्रीवकौस्तुभस्तथां प्रद्युम्नच्चानिरुद्धच्च हयग्रीवच्च सूकरः मत्स्यः परशुरामच्च प्रह्लादो बलिरेव च शरण्यच्चैव नित्यच्च बुद्धो मुक्ता शरीरभृतं करदूषणहन्ता च रावणस्य प्रमर्दनः सीतापतिच्च वर्धिष्णुर्भरतच्च तथैव च कुम्भेन्द्रजिन्निहन्ता च कुम्भकर्णप्रमर्दनः नरान्तकान्तकच्चैव देवान्तकविनाशनः दुष्टासुरनिहन्ता च सम्बरारिस्तथैव च नरकस्य निहन्ता च त्रिशेषस्य विनाशनः यमलार्जुनभेत्ता च तपोहितकरस्तथा वादित्रं चैव वाद्यं च बुद्धश्चैव वरप्रदः सारः सारप्रियः सौरः कालहन्त्रुनिकृन्तनः अगस्त्यो देवलच्छैव नारदो नारदप्रियः प्राणोपानस्तथा व्यानो रजस्तत्त्वं तमं सरतम् उदानच्च समानच्च भेषजं च विषक्तधा कूटस्थस्वच्छरूपच्च सर्वदेहविवर्जितः चक्षुरिन्द्रियहीनच्च वागिन्द्रियविवर्जितः हस्तेन्द्रियविहीनच्च पादाभ्यां च विवर्जितः पायोपस्थिविहीनच्च महातापविवर्जितः प्रबोधेन विहीनच्च बुद्ध्या चैव विवर्जितः चेतसा विगतच्चैव प्राणेन च विवर्जितः अपानेन विहीनच्च व्यानेन च विवर्जितः उदानेन विहीनच्च समासेन न विवर्जितः आकाशेन विहीनच्च वायुना परिवर्जितः अग्निना च विहीनच्च उदकेन विवर्जितः पृथिव्या च विहीनच्च शब्देन च विवर्जितः स्पर्शेन च विहीनच्च सर्वरूपविवर्जितः रागेन विगतच्चैव अघेन परिवर्जितः शोकेन रहितच्चैव वचसा परिवर्जितः रजो विवर्जितच्चैव विकारैषड्भिरेव च कामेन वर्जितच्चैव क्रोधेन परिवर्जितः लोभेन विगतच्चैव दम्भेन च विवर्जितः सूक्ष्मच्चैव सुसूक्ष्मच्च स्थूलास्थूलतरस्तथा विशारदो बलाध्यक्षः सर्वस्य क्षोभकस्तथा प्रकृतेः क्षोभकच्चैव महतः क्षोभकस्तथा भूतानां क्षोभकच्चैव बुद्धेश्च क्षोभकस्तथा ब्रह्मणः क्षोभकच्चैव रुद्रस्य क्षोभकस्तथा इन्द्रियाणां क्षोभकच्च विषयक्षोभकस्तथा अगम्यचक्षुरादेच्छ श्रोत्रागम्यस्तथैव च अगम्यच्चैव पाणिभ्यां पदागम्यस्तथैव च अग्राह्यो मनमत्सच्चैव बुद्ध्याग्राह्यो हरिस्तथा अहं बुद्ध्या तथा ग्राह्य चेतसा ग्राह्य एव च शङ्खपाणिश्चाव्ययच्च गदापाणिस्तथैव च सारङ्गपाणिश्च कृष्णश्च ज्ञानमूर्तिः परं तपः
तपस्वी ज्ञानगम्यो हि ज्ञानी ज्ञानविदेव चां ज्ञेयश्च ज्ञेयहीनश्च ज्ञप्तिश्चैतन्यरूपकः भावो भाव्यो भवकरो भावनो भवनाशनः गोविन्दो गोपतिर्गोपः सर्वगोपीसुखप्रदः गोपालो गोगतिश्चैव गोमतिर्गोदरस्तथा उपेन्द्रश्च नृसिंहश्च सौरिश्चैव जनार्दनः आरनेयो बृहद्भानुर्बृहदीप्तिसत्सदेव चां दामोदरस्त्रिकालश्च कालज्ञकालवर्जितः त्रिसन्ध्यो द्वापरं त्रेता प्रजाद्वारं त्रिविक्रमः विक्रमो दण्डहस्तश्च हेकदण्डी त्रिदण्डधृकम् सामभेदस्तथोपायः सामरूपी च सामगः सामवेदो ह्यधर्वश्च सुकृतः सुतरोपणः अथर्ववेदविच्छैव ह्यधर्वाश्च एव चां ऋग्रोऽपि चैव ऋग्वेदेषु प्रतिष्ठितः यजुर्वेत्ता यजुर्वेदो यजुर्वेदविदेकपातं बहुपाच्य सुपाच्यैव तदैव च सहस्रपातं चतुष्पाच्य द्विपाच्यैव स्मृतिर्न्यायो यमो बली सन्न्यासी चैव सन्न्यासः शत्रुराश्रम एव च ब्रह्मचारी गृहस्थश्च वानप्रस्थश्च भिक्षुकः ब्राह्मणक्षत्रियो वैश्यः शूद्रो वर्णस्तथैव चां शीलतः शीलसम्पन्नो दुःशीलपरिवर्जितः मोक्षोऽध्यात्मसमाविष्णः स्तुतिस्तोता च पूजकः पूज्यो वाक्करणं चैव वाच्यं चैव तु वाचकः वेत्ता व्याकरणं चैव वाक्यं चैव च वाक्यवितं वाक्यगम्यस्तीर्थवाप्यतीर्थस्तीर्थी च तीर्थवितं तीर्थाधिपूतः साङ्ख्यश्च निरक्तं त्वधिदैवतं प्रणवे सच्च प्रणवेन प्रवन्दितः प्रणवेन च लक्षो वै गायत्री च गदाधरः शालग्रामनिवासी च सालग्रामस्तथैव चां जलसायी योगसायी शेषसायी कुशेशयः महीभर्ता च कार्यं च कारणं పృథివీధరः. సాయిరామండి. 19వ రోజు పారాయణం సంపూర్ణం.